अथ जन्मङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्ये विविधेरुपहारके सम्पूजिताय भक्तोघे सीताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गम् अभीप्सता सद्यः फलप्रदं नृणा तस्य वक्ष्यामि सत्पतेः अस्य श्रीजन्मङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनाम स्तोत्रमन्त्रस्य शतानन्दर्षिः अनुष्टुपछन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानं वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेरमुदा धर्मनन्दनमहं विचिन्तये श्रीकृष्णः श्रीवासुदेवो नरनारायणप्रभु भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदेवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहार तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृतेऽर्थिकार्चितः क्षमानिधि सदो निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिर्निर्दोषो असुरगुर्वादिमोहनः अतिकारुण्यनयनः उद्भवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः सत्शास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलद्वीट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रितसंस्कृतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोह रुजुः सर्वोपकारकः नियामकश्च उपशमा स्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताश्रमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूत विमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपः नानागुणविचेष्टितः इत्येतत्परमं स्तोत्रं जनमङ्गल इति सङ्गीतं यः पठेत् तेन पठितं भवेद्वै सर्वमङ्गलं यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेत् च वा एततस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किम् अपि हरिकृष्णप्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसा योगिनीनां तथा बालग्रहादीनाम् उपद्रवः अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत् गृहीभिस्त्यागिभिश्चापि पठनीयमिदं ततः पठनीयमिदं ततः पठनीयमिदं ततः इति श्रीशतानन्दमुनिविरचितं श्रीजन्मङ्गलाख्यं स्तोत्रं श्रीहर्यष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।
अथ जन्मङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्ये विविधेरुपहारके सम्पूजिताय भक्तोघे सीताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गम् अभीप्सता सद्यः फलप्रदं नृणा तस्य वक्ष्यामि सत्पतेः अस्य श्रीजन्मङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनाम स्तोत्रमन्त्रस्य शतानन्द ऋषिः अनुष्टुपछन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानं वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेरमुदा धर्मनन्दनमहं विचिन्तये श्रीकृष्णः श्रीवासुदेवो नरनारायणप्रभु भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदेवतः मरुत्सुतप्रियः काली भैरवाद्यति भीषणः जितेन्द्रियो जिताहार तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृतेऽर्थिकार्चितः क्षमानिधि सदो निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिर्निर्दोषो असुरगुर्वादिमोहनः अतिकारुण्यनयनः उद्भवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः सत्शास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलद्वीट कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रितसंस्कृतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोहः ऋजुः सर्वोपकारकः नियामकश्च उपशमा स्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताश्रमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूत विमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपः नानागुणविचेष्टितः इत्येतत्परमं स्तोत्रं जनमङ्गल इति सङ्गीतं यः पठेत् तेन पठितं भवेद्वै सर्वमङ्गलं यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेत् च वा एततस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किम् अपि हरिकृष्णप्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसा योगिनीनां तथा बालग्रहादीनाम् उपद्रवः अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवे गृहीभिस्त्यागिभिश्चापि पठनीयमिदं ततः पठनीयमिदं ततः पठनीयमिदं ततः इति श्रीशतानन्दमुनि विरचितं श्रीजन्मङ्गलाख्यं स्तोत्रं श्रीहर्यष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।
अथ जन्मङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्ये विविधेरुपहारके सम्पूजिताय भक्तोघे सीताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गम् अभीप्सता सद्यः फलप्रदं नृणा तस्य वक्ष्यामि सत्पतेः अस्य श्रीजन्मङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनाम स्तोत्रमन्त्रस्य शतानन्दर्षिः अनुष्टुपछन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानं वर्णिवेशरमणीयदर्शनं मन्दहासरुचिरात्मनाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये श्रीकृष्णः श्रीवासुदेवो नरनारायणप्रभु भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदेवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहार तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृतेऽर्थिकार्चितः क्षमानिधिः सदो निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिर्निर्दोषो असुरगुर्वादिमोहनः अतिकारुण्यनयनः उद्भवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः सत्शास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलद्वीट कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रितसंस्कृतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैश्रवक्रतुकारकः पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्च उपशमा स्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताश्रमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपः नानागुणविचेष्टितः इत्येतत्परमं स्तोत्रं जनमङ्गल इति सङ्गीतं यः पठेत् तेन पठितं भवेद्वै सर्वमङ्गलं यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेत् च वा एततस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किम् अपि हरिकृष्णप्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसा योगिनीनां तथा बालग्रहादीनाम् उपद्रवः अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत् गृहीभिस्त्यागिभिश्चापि पठनीयमिदं ततः पठनीयमिदं ततः पठनीयमिदं ततः इति श्रीशतानन्दमुनिविरचितं श्रीजन्मङ्गलाख्यं स्तोत्रं श्रीहर्यष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।
अथ जन्मङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्ये विविधेरुपहारके सम्पूजिताय भक्तोघे सीताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गम् अभीप्सता सद्यः फलप्रदं नृणा तस्य वक्ष्यामि सत्पतेः अस्य श्रीजन्मङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनाम स्तोत्रमन्त्रस्य शतानन्दर्षिः अनुष्टुपछन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानं वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये श्रीकृष्णः श्रीवासुदेवो नरनारायणप्रभु भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदेवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहार तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृतेऽर्थिकार्चितः क्षमानिधि सदो निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिर्निर्दोषो असुरगुर्वादिमोहनः अतिकारुण्यनयनः उद्भवात्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकारब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः सत्शास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलद्वीट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रितसंस्कृतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्च उपशमा स्थितिर्विनयवान् गुरुः अजाद्वैरी निर्लोभो महापुरुष आत्मदः अखण्डिताश्रमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपः नानागुणविचेष्टितः इत्येतत्परमं स्तोत्रं जनमङ्गल इति सङ्गीतं यः पठेत् तेन पठितं भवेद्वै सर्वमङ्गलं यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेत् च वा एततस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किम् अपि हरिकृष्णप्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसा योगिनीनां तथा बालग्रहादीनाम् उपद्रवः अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत् गृहीभिस्त्यागिभिश्चापि पठनीयमिदं ततः पठनीयमिदं ततः पठनीयमिदं ततः इति श्रीशतानन्दमुनिविरचितं श्रीजन्मङ्गलाख्यं स्तोत्रं श्रीहर्यष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।
अथ जन्मङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्ये विविधेरुपहारके सम्पूजिताय भक्तोघे सीताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गम् अभीप्सता सद्यः फलप्रदं नृणा तस्य वक्ष्यामि सत्पतेः अस्य श्रीजन्मङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनाम स्तोत्रमन्त्रस्य शतानन्दर्षिः अनुष्टुपछन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानं वर्णिवेशरमणीयदर्शनं मन्दहासरुचिरात्मनाम्बुजं पूजितं सुरनरोत्तमेरमुदा धर्मनन्दनमहं विचिन्तये श्रीकृष्णः श्रीवासुदेवो नरनारायणप्रभु भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदेवतः मरुत्सुतप्रियः काली भैरवाद्यति भीषणः जितेन्द्रियो जिताहार तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृतेऽर्थिकार्चितः क्षमानिधिः सदो निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिर्निर्दोषो असुरगुर्वादिमोहनः अतिकारुण्यनयनः उद्भवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकारब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः सत्शास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलद्वीट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रितसंस्कृतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोहः ऋजुः सर्वोपकारकः नियामकश्च उपशमा स्थितिर्विनयवान् गुरुः अजाद्वैरी निर्लोभो महापुरुष आत्मदः अखण्डिताश्रमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपः नानागुणविचेष्टितः इत्येतत्परमं स्तोत्रं जनमङ्गल इति सङ्गीतं यः पठेत् तेन पठितं भवेद्वै सर्वमङ्गलं यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेत् च वा एततस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किम् अपि हरिकृष्णप्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसा योगिनीनां तथा बालग्रहादीनाम् उपद्रवः अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत् गृहीभिस्त्यागिभिश्चापि पठनीयमिदं ततः पठनीयमिदं ततः पठनीयमिदं ततः इति श्रीशतानन्दमुनिविरचितं श्रीजन्मङ्गलाख्यं स्तोत्रं श्रीहर्यष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।
अथ जन्मङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्ये विविधेरुपहारके सम्पूजिताय भक्तोघे सीताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गम् अभीप्सता सद्यः फलप्रदं नृणा तस्य वक्ष्यामि सत्पतेः अस्य श्रीजन्मङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनाम स्तोत्रमन्त्रस्य शतानन्दर्षिः अनुष्टुपछन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानं वर्णिवेशरमणीयदर्शनं मन्दहासरुचिरात्मनाम्बुजं पूजितं सुरनरोत्तमेरमुदा धर्मनन्दनमहं विचिन्तये श्रीकृष्णः श्रीवासुदेवो नरनारायणप्रभु भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदेवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहार तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृतेऽर्थिकार्चितः क्षमानिधिः सदो निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्याप्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिर्निर्दोषो असुरगुर्वादिमोहनः अतिकारुण्यनयनः उद्भवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः सत्शास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलद्वीट कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रितसंस्कृतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोह रुजुः सर्वोपकारकः नियामकश्च उपशमः स्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताश्रमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपः नानागुणविचेष्टितः इत्येतत्परमं स्तोत्रं जनमङ्गल इति सङ्गीतं यः पठेत् तेन पठितं भवेद्वै सर्वमङ्गलं यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेत् च वा एततस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किम् अपि हरिकृष्णप्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसा योगिनीनां तथा बालग्रहादीनाम् उपद्रवः अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत् ब्रूहिभिस्त्यागिभिश्चापि पठनीयमिदं ततः पठनीयमिदं ततः पठनीयमिदं ततः इति श्रीशतानन्दमुनिविरचितं श्रीजन्मङ्गलाख्यं स्तोत्रं श्रीहर्यष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।
अथ जन्ममङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्ये विविधेरुपहारके सम्पूजिताय भक्तोघे सीताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गम् अभीप्सता सद्यः फलप्रदं नृणा तस्य वक्ष्यामि सत्पतेः अस्य श्रीजन्ममङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनाम स्तोत्रमन्त्रस्य शतानन्दऋषिः अनुष्टुपछन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानं वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेरमुदा धर्मनन्दनमहं विचिन्तये श्रीकृष्णः श्रीवासुदेवो नरनारायणप्रभु भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदेवतः मरुत्सुतप्रियः काली भैरवाद्यति भीषणः जितेन्द्रियो जिताहार तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृतेऽर्थिकार्चितः क्षमानिधि सदो निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिर्निर्दोषो असुरगुर्वादिमोहनः अतिकारुण्यनयनः उद्भवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकारब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः सत्शास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलद्वीट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रितसंस्कृतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्च उपशमा स्थितिर्विनयवान् गुरुः अजाद्वैरी निर्लोभो महापुरुष आत्मदः अखण्डिताश्रमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपः नानागुणविचेष्टितः इत्येतत्परमं स्तोत्रं जनमङ्गल इति सङ्गीतं यः पठेत् तेन पठितं भवेद्वै सर्वमङ्गलं यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेत् च वा एततस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किम् अपि हरिकृष्णप्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसा योगिनीनां तथा बालग्रहादीनाम् उपद्रवः अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत् गृहीभिस्त्यागिभिश्चापि पठनीयमिदं ततः पठनीयमिदं ततः पठनीयमिदं ततः इति श्रीशतानन्दमुनि विरचितं श्रीजन्ममङ्गलाख्यं स्तोत्रं श्रीहर्यष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।
अथ जन्ममङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्ये विविधेरुपहारके सम्पूजिताय भक्तोघे सीताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गम् अभीप्सता सद्यः फलप्रदं नृणा तस्य वक्ष्यामि सत्पदेः अस्य श्रीजन्ममङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनाम स्तोत्रमन्त्रस्य शतानन्दर्षिः अनुष्टुपछन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानं वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेरमुदा धर्मनन्दनमहं विचिन्तये श्रीकृष्णः श्रीवासुदेवो नरनारायणप्रभु भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदेवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहार तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृतेऽर्थिकार्चितः क्षमानिधिः सदो निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिर्निर्दोषो असुरगुर्वादिमोहनः अतिकारुण्यनयनः उद्भवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः सत्शास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलद्वीट कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रितसंस्कृतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोह रुजुः सर्वोपकारकः नियामकश्च उपशमा स्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डितार्षमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूत विमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपः नानागुणविचेष्टितः इत्येतत्परमं स्तोत्रं जनमङ्गल इति सङ्गीतं यः पठेत् तेन पठितं भवेद्वै सर्वमङ्गलं यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेत् च वा एततस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किम् अपि हरिकृष्णप्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसा योगिनीनां तथा बालग्रहादीनाम् उपद्रवः अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत् गृहीभिस्त्यागिभिश्चापि पठनीयमिदं ततः पठनीयमिदं ततः पठनीयमिदं ततः इति श्रीशतानन्दमुनिविरचितं श्रीजन्ममङ्गलाख्यं स्तोत्रं श्रीहर्यष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।
अथ जन्ममङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्ये विविधेरुपहारके सम्पूजिताय भक्तोघे सीताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गम् अभीप्सता सद्यः फलप्रदं नृणा तस्य वक्ष्यामि सत्पदेः अस्य श्रीजन्ममङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनाम स्तोत्रमन्त्रस्य शतानन्दऋषिः अनुष्टुपछन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानं वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये श्रीकृष्णः श्रीवासुदेवो नरनारायणप्रभु भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदेवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहार तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृतेऽर्थिकार्चितः क्षमानिधि सदो निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिर्निर्दोषो असुरगुर्वादिमोहनः अतिकारुण्यनयनः उद्भवात्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः सत्शास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलद्वीट कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रितसंस्कृतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोह रुजुः सर्वोपकारकः नियामकश्च उपशमा स्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताश्रमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपः नानागुणविचेष्टितः इत्येतत्परमं स्तोत्रं जनमङ्गल इति सङ्गीतं यः पठेत् तेन पठितं भवेद्वै सर्वमङ्गलं यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेत् च वा एततस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किम् अपि हरिकृष्णप्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसा योगिनीनां तथा बालग्रहादीनाम् उपद्रवः अभिचारो रिपुकृतो रोगश्चान्योपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत् ब्रूहिभिस्त्यागिभिश्चापि पठनीयमिदं ततः पठनीयमिदं ततः पठनीयमिदं ततः इति श्रीशतानन्दमुनि विरचितं श्रीजन्ममङ्गलाख्यं स्तोत्रं श्रीहर्यष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।
अथ जन्ममङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्ये विविधेरुपहारके सम्पूजिताय भक्तोघे सीताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गम् अभीप्सता सद्यः फलप्रदं नृणा तस्य वक्ष्यामि सत्पतेः अस्य श्रीजन्ममङ्गलाख्यस्य श्रीहर्यष्टोत्तरशतनाम स्तोत्रमन्त्रस्य शतानन्दऋषिः अनुष्टुपछन्दः धर्मनन्दनः श्रीहरिर्देवता धार्मिक इति बीजं बृहद्व्रतधर इति शक्तिः भक्तिनन्दन इति कीलकं चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः अथ ध्यानं वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये श्रीकृष्णः श्रीवासुदेवो नरनारायणप्रभु भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः कृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदेवतः मरुत्सुतप्रियः काली भैरवाद्यति भीषणः जितेन्द्रियो जिताहार तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृतेऽर्थिकार्चितः क्षमानिधि सदो निद्रो ध्याननिष्ठस्तपः प्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्तिर्निर्दोषो असुरगुर्वादिमोहनः अतिकारुण्यनयनः उद्भवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः सत्शास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलद्वीट कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरद्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिः श्रितसंस्कृतिमोचनः उदारः सहजानन्दः साध्वीधर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतनसन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्य प्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडूर्मी विजयक्षमः निरहङ्कृतिरद्रोह रुजुः सर्वोपकारकः नियामकश्च उपशमा स्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताश्रमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपः नानागुणविचेष्टितः इत्येतत्परमं स्तोत्रं जनमङ्गल इति सङ्गीतं यः पठेत् तेन पठितं भवेद्वै सर्वमङ्गलं यः पठेत् शृणुयाद् भक्त्या त्रिकालं श्रावयेत् च वा एततस्य तु पापानि नश्येयुः किल सर्वशः एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किम् अपि हरिकृष्णप्रसादतः भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसा योगिनीनां तथा बालग्रहादीनाम् उपद्रवः अभिचारो रिपुकृतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत् ब्रूहिभिस्त्यागिभिश्चापि पठनीयमिदं ततः पठनीयमिदं ततः पठनीयमिदं ततः इति श्रीशतानन्दमुनि विरचितं श्रीजन्ममङ्गलाख्यं स्तोत्रं श्रीहर्यष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।